गणाधिपतये नमः। ध्यानावाहनादि षोडशोपचार पूजया भगवान् सर्वात्मकः आवाहित श्री वरसिद्धि विनायक स्वामिनः सुप्रीयताम्। आपातालनभस्थलान्त भुवन ब्रह्माण्डमा विस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकान् जपन् ध्यायेत् दीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम्। ओं गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिः सीदसादनं श्रीमन्महागणाधिपतये नमो नमः। ओं शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे यन्ता च मे दर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे यात ईशः शिवतमा शिवं बभूवते धनुः शिवा शरव्यायात्पतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात ईशुः शिवतमा शिवं बभूवते धनुः शिवा शरव्यायावतया नो रुद्रमुडय याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्त పెరుగు తీసుకోండి. పాలు పెరుగు అయిపోయిన తర్వాత పండ్ల రసాలకు వెళ్ళండి. యాతే రుద్రశివా తనూరఘోరా పాపకాశిని వదామసి యథా నస్సర్వమిజ్జగదయక్ష్మగుం సుమనా అసత్ అధ్యవోచదధివక్తా ప్రథమో దైవ్యోభిషక్ అహీగుశ్చ సర్వాన్ జంభయన్ సర్వాశ్చయాతు ధాన్యః అసౌ యస్తామ్రో అరుణౌ తవ భృస్సు మంగళః असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्वमुभयोरार्नियोर्जा याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनुस्वगुं सहस्राक्षशिते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यन्दनुः कपर्दिनो विशल्यो बाणवागुम् उत तया अस्मान् विश्वदस्वमयक्ष्मया परिभुज नमस्ते अस्वायुधाय नातताय दृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने ईश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो नमः। हरिकेशेभ्यः पशूनां पतये नमो नमः। सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बब्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्येत्यै जगतां पतये नमो नमो रुद्राय तथापिने क्षेत्राणां पतये नमो नमः। सूताय हरिणां पतये नमो नमः। उच्छैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः। कृष्णवीताय धावते सत्त्वानां पतये नमः। नमः सहमानाय निव्याधिना व्याधिनीनां पतये नमो नमः। ककुबाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन ईषुधिमते तस्कराणां पतये नमो नमो वन्यानां पतये नमो नमः। श्रीकाविभ्यो जिगागुंसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्जरद्भ्यः प्रकृन्तानां पतये नमो नमः। उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः। इषुमद्भ्यो धन्वाविद्भ्यश्च वो नमो नमः। आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः। आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमः। स्वपद्भ्यो विद्यभ्यश्च वो नमो नमः। अष्टभ्यो दावद्भ्यश्च वो नमो नमः। सभाभ्यः सभापतिभ्यश्च वो नमो नमः। रथेभ्यो रथपतिभ्यश्च वो नमो नमः। सेनाभ्यः सेनानिभ्यश्च वो नमो नमः। क्षत्रभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः। कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः। पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमो। इषुकृद्भ्यो दन्वकृद्भ्यश्च वो नमो नमः। मृगायुभ्यश्वनिभ्यश्वयो नमो नमो। अश्वभ्यो अश्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः। शर्वाय च पशुपतये च नमो। नीलग्रीवाय च शितिकण्ठाय च नमः। कपर्दिने च व्युप्तकेशाय च नमः। सहस्राक्षाय च शतधन्वने च नमो। गिरिशाय च शिपिविष्टाय च नमः। ग्रियाय च प्रथमाय च नमः। आशवे चाजिराय च शीघ्रियाय च शीभ्याय च नमः। ऊर्म्याय च अवस्वन्याय च नमः। स्रोतस्याय च दीप्याय च
नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च गल्भाय च नमो जगन्याय च बुध्न्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्व्याय च उर्वर्याय च कल्याय च नमः श्लोक्याय च वस्वन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च आशुरधाय च नमः शूराय च अवबिन्धद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्यास्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मेन्याय च नमः सिकत्याय च प्रबाह्याय च नम इरिण्याय च प्रपद्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोश्चाय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः नमो नमः काट्याय च गह्वरेश्याय च नमो हृदयाय च नवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च ओलप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमानाय चाभिघ्नते च नमः आक्किदते च प्रक्किदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनुः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षेद्वीराय प्रभरामहे मतिं यथा नश्यमस्द्विपदे शमस्द्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विदे स्तुहे श्रुतङ्गार्तं सदं युवानं मृगन्न भीमम् उपहत्नुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव बन्धुसेनाः परिणो रुद्रस्य हेतर्वृणक्तपरित्वेष्वस्य धुर्मतिरगायोः अवस्तिरामघवद्भ्यस्त्वतनुष्वमीढ्भस्तोकायतनयाय मृडया मीढुष्टमशिवतमया सामीशानो भगवः पराचीनामुकाकृति सहस्राणि सहस्रशो ये रुद्रा अतिभूम्या तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा शर्वा अधक्षमाचरः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानाम् अधिपतयो विशिखासक्कपर्दिनः ये पथां पतिरक्षय ऐलभृताय व्युदः ये तीर्थानि प्रचरन्तु शुक्रावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते योजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयुतं पाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व विष्णुर्विष्णुर्विष्णुः ॐ अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतं वाजस्य मे प्रसवश्च मे प्रयतिश्च मे
प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च माधीतं च मे वाक् च मे मनश्च मे चक्षुर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परूगुंसि च मे शरीराणि च मे ज्येष्ठं च माधिपत्यं च मे मन्युश्च मे भामश्च मे अश्च मे अम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राहुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वश मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपदं च मरुद्धं च मे रुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे गिरयश्च मे पर्वताश्च मे सिकदाश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे पशव आरण्याश्च यज्ञ मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अंतरिक्षं च मे इन्द्रश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऋतुग्रहाश्च मे तिग्रहाश्च मे ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णवतश्च मे सारस्वतश्च मे पौष्णश्च मे पत्नीवतश्च मे हारियोजनश्च मे प्रोढाश्च मे पशदाश्च मे अवभृतश्च मे स्वगकारश्च मे स्वदश च मे नवदश च मे चत्वारिगुंशश्च मे चतुश्चत्वारिगुंशश्च मे अष्टाचत्वारिगुंशश्च मे वाजश्च सुवर्च सुवश्च मूर्धा च व्यश्न्यास्ति यतो निदहाति वेदः स नः परुषदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः।